भद्रार कृष्णवेणी जगौतमी भागीरथे च विख्याताः पञ्चगङ्गाः प्रकीर्तिताः आयान्तिरेव पूजार्थम् उदरदक्षयकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवम् आत्मानं च सम्प्रोक्ष्य पुष्पाक्षतान् गृहीत्वा गणपतिं स्वामेः गोविन्दवीणापुंसरवस्तौ ज्येष्ठराय ब्रह्मणां ब्रह्मणस्वरान् शृण्वन्नोदभिश्रीदधातरम् अस्मिन् श्रीमहागणाधिपतिमावाहयामि स्थापयामि पूजयामि अस्मिन् पुनरस्माद्रक्ष्य पुनः प्राणमहेनो देहि भगं यक्षियं सूर्यमुत्तरं तमुदेवया स्वस्ति पूर्णमयि प्राणामरमापः प्राणानैवेधा सार्वपह्वयते श्रीमहागणाधिपतये नमः स्थिरो भवा वरदो भवा मुखो भवा प्रसन्नो भवा स्थिरासनं कुरु ध्यानं वक्रतुण्डमहाकायकोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु श्रीमहागणाधिपतये नमः ध्यायामि श्रीमहागणाधिपतिम् आवाहयामि श्रीमहागणाधिपतये नमः नमस्कृतं समर्पयामि श्रीमहागणाधिपतये नमः पादयोः पाद्यं समर्पयामि श्रीमहागणाधिपतये नमः हस्तेषु अर्घ्यं समर्पयामि श्रीमहागणाधिपतये नमः मुखेर्धात्मनीयं समर्पयामि श्रीमहागणाधिपतये नमः औपचारिकस्नानम् स्वस्ति स्वायोगिनोऽध्यायन्ति नित्यं ब्रह्मात्मं विष्णुत्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं वर्णादिं तदनन्तरं मनुस्वारप्रतरार्थे नानानन्तरं समर्पयामि श्रीमहागणाधिपतये नमः वस्त्रं समर्पयामि श्रीमहागणाधिपतये नमः वस्त्रं समर्पयामि श्रीमहागणाधिपतये नमः पवीतं समर्पयामि सर्वपवीतधारणानन्तरं धारणीयं समर्पयामि श्रीमहागणाधिपतये नमः दिव्यश्रीचन्दनं समर्पयामि श्रीमहागणाधिपतये नमः दिव्यश्रीचन्दनं समर्पयामि श्रीमहागणाधिपतये नमः अलङ्करणार्थमक्षतां समर्पयामि अक्षतैः पूजयामि पुष्पैः पूजयामि ओं सुमुखाय नमः मेघदन्ताय नमः कपिलाय नमः गणकर्णकाय नमः ब्रह्मोदराय नमः विकटाय नमः ओं विघ्नराजाय नमः गणाधिपाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः भागदन्ताय नमः विकारणाय नमः वक्रतुण्डाय नमः शुक्लकर्णाय नमः हेरम्बाय नमः स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः श्रीमहागणाधिपतये नमः नानाविधपरिमलपत्रपुष्प अक्षतां समर्पयामि शुभम् इधर महागणाधिपतये नमः महागणाधिपतये नमः धूपमाग्रापयामि साज्यमेकार्धसंयुक्तं बन्धेन योजितं प्रियङ्ग्रहाणं गरन्दीपं त्रैलोक्यविरामः सत्यादीपं मरयस्थानदेवाय परमात्मने राजं च विराजं च विष्णुर्विराजनो
गजानन भगवान की जय। मुखस्तेकरन्दस्तकपिलो गजकर्णकः लम्बोदरस्तविगणो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः वक्रतुण्डस्वरूपकरणो हिरण्यस्कन्धपूर्वजः षोडशैतानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे तथा सङ्ग्रामे दुर्गादेषु विघ्नस्तस्य न जायते श्रीमहागणाधिपतये नमः। तव पादारविन्दयोः वेदोक्तदीपसूर्णमन्त्रपुष्पाञ्जलिं समर्पयामि। आत्मप्रदक्षिणनमस्कारान् समर्पयामि। सर्वसाम्राज्यसर्वोपचारान् समर्पयामि। सूर्याग्र्यादिजोनो सम्पूर्णदायानि सत्यमन्दिरमर्चितं मन्महीनं भक्तिहीनं गणाधिपः यत्पूजितं मया देवा परिपूर्णन्दरस्त्रयाध्यानावाहनादिषोडशोपचारपूजया भोगान्तर्वात्महादेवी महागणाधिपतिः सुप्रेरसुप्रसन्नो व्रतो भव। उत्तरे शुभकर्मण्यविघ्नमस्तु भवन्तो ब्रुवन्तु उत्तरे शुभकर्मण्यविघ्नमस्तु श्रीमहागणाधिपतिप्रसादं शिरसा गृह्णामि। पूर्वोक्ते मङ्गलविशेषविशिष्टायां शुभातिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं श्रीवाराहीदेव्याः प्रीत्यर्थं सम्भवद्भिः तदव्यैः सम्भवद्भिः पदार्थैः सम्भवितानि येन यथाशक्तिः श्रीसूक्तपूजाध्यानेन ध्यानावाहनादि षोडशोपचारपूजां करिष्ये तरङ्ग ध्यानम्। ॐ शब्दब्रह्ममयी दरादरमयी ज्योतिर्मयी वाङ्मयी नित्यानन्दमयी निरञ्जनमयी तत्त्वमयी जन्मयी तत्त्वातीतमयी परात्परमयी माजामयी श्रीमयी सर्वैश्वर्यमयी सराशोमयी वाग्वाहिनीनाम्बिके वराहमुखे विद्महे दण्डनाथाय धीमहि तन्नो हरिः प्रचोदयात्। वाराह्यम्बायै नमः ध्यायामि। वाराह्यम्बायै नमः आवाहयामि। वाराह्यम्बायै नमः नवरत्नस्थित ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः आवाहयामि। ॐ तां महावह जातवेदो लक्ष्मीवरपगामिनीं तस्यां हिरण्यं लिङ्गे जङ्गामष्टं पुरुषानहं नवरत्नकटिदेहमसिंहासनं समर्पयामि। ॐ अश्वपूर्वामृतमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीं वक्वये श्रीर्मा देवीर्षदां वाराह्यम्बायै नमः। पादयोः पाद्यं समर्पयामि। पादयोः पाद्यं समर्पयामि। ॐ कांसोहिरण्यप्राकारामार्द्राञ्जलं देवतां तर्पयन्ति मध्ये स्थितां ब्रह्मवर्णान्तां विषपक्वये श्रियं वाराह्यम्बायै नमः। हस्तेषु अर्घ्यं समर्पयामि। ॐ चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पत्नीमीं शरणमहं प्रपद्ये अलक्ष्मीर्वेणुष्यतां तां वृणे वाराह्यम्बायै नमः। मुखे शुद्धाचमणीयं समर्पयामि। ॐ आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलाशुभागदन्तमायान्तरायाश्च बाह्याः लक्ष्मीः वाराह्यम्बायै नमः। मधुवर्गं समर्पयामि। ॐ आप्यायस्वतमेतुते विश्वदस्वमवृष्णिजं भवावाजस्य सङ्गते क्षीरेण स्नपयामि। क्षीरेण स्नपयामि। ॐ दधिक्रादन्नोकारिषं जिष्णोरश्मस्य वाजिनः प्रभिणमुखाकरप्रण आयुपंसितारिषतु दध्ना स्नपयामि। विक्रमधिज्योतिरसितेजो देवो वस्वपितोत्पन्नात्मच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नपयामि। मधुवातारतायते मधुक्षरन्त्रिबिम्बवः माध्वीर्णसन्कोटधीः मधुनक्तमुतोषसि मधुमत्पार्थिरगुण्डजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागं वस्तु सूर्यः माध्वीर्गावो भवन्तु मधुरा स्नपयामि। स्वादुपवस्परिव्याय जन्मने स्वादुरिन्द्राय ध्वविराम्णे स्वादुरमित्राय वरुणाय वायवे बृहस्पतये मधुमागं वदाभ्यः कर्करया स्नपयामि। या फलिनीर्या अफलाः पुष्पाया पुष्पिणीः बृहस्पतिप्रसोदास्तानो मञ्चन्वगुंहसः फलोदकेन स्नपयामि। ॐ भूमिर्भूम्नाद्योर्वर्णान्तरिक्षं महित्वा उपस्थे ते देव्यधिदेव्यमन्नादमन्नाद्यायादधे आयङ्गो पुष्यक्रमे रसन्मादरं पुनः सुचरञ्च प्रयन्सुवः त्रिगुंशद्धामभिदागति वाक्पतङ्गाय श्रिये प्रत्यस्य वहाद्युभिः तस्य प्राणागवानत्यन्तस्य हृदयोदरः यक्षन्महिरस्सुवः यद्वाक्परोपमन्यणायदवत्या सुकल्पमग्ने तत्तव पुनस्त्वद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् वेदी देवी वसुन्धरा स्यात् वसुधा देवी
वासुकी ब्रह्मवक्षसः पितॄणां श्रोत्रञ्जक्षुरवणः देवी हिरण्यगर्भिणी देवी प्रसूतैः सदने सत्यागने सीता समुद्रवती सावित्री आनो देवी मह्यङ्गी महोधरणी महोध्यतिष्ठतु शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरसिज इह वायुपती जलशयनी स्वयंथा राजा सत्यम्भो परिमेदिनी स्वपरिधत्तङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमामि अच्युतवल्लभाम् धनुर्धराय विद्महे धर्मसिद्ध्यै च धीमहि तन्नो धराः प्रचोदयात् शृण्वन्ति श्रोणामृतस्य गोपां पुण्यामस्यावशुनोमि वाचं महीं देवीं विष्णुपत्नीमजूर्यां प्रतीचीमेनागुं हविषाय जामः रेधाविष्टरुगाय विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तत्सोमैश्वरविक्षमाना पुण्यकृश्लोकयितमानाय गृह्णति स्योना पृथिवी भवानक्षरानिवेशनी यशानः सर्वसप्रथाः अदितिर्देवा गन्धर्वा मनुष्य पितरोऽसुरास्तेषां सर्वभूतानां माता मेदिनी महता मही सावित्री गायत्री जगत्युर्वे पृथ्वी बहुला विश्वाभूता कतमाकाया सा सत्येत्यमृते दिवतिष्ठः इक्षुषायवदस्य भराढ्ये पारिजाततरुषोभिर्मूले वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधरित्रीं श्यामां विचित्रां नवरत्नभूषितां चतुर्भुजां तुङ्गपयोधरान्विताम् इन्दीवराक्षीं नवशालिमञ्जरीं सुगन्धधानां शरणं भजामहे सत्त्वमिव तिजगुणा पुनन्तो यत्र धीरा मनसा वाचवक्रदा अपराधाय सख्यादिजातते भद्रैषा लक्ष्मीर्निहिताधिवाची ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैर्यङ्गैः स्तुष्ट्वागुंसस्तनोभिः विषेम देवहितं यरायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमो ब्रह्मणे नमो अस्मभ्यजे नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 नमो वाचे याचोदिता याशानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मामामृषयो मन्त्रकृतो मन्त्रपतयः पराधर्मामृषीः मन्त्रकृतो मन्त्रपतिः परारां वैश्वरेवीं वाचमुद्यासगुं शिवामतस्तां दुष्टान् देवेभ्यः शर्ममेद्यौ शर्म पृथिवी शर्म विश्वपदं जगत् शर्म चन्द्रस्य सूर्यस्य शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृणमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानो मृत्योर्मापातं प्राणापानो मामाहादिष्टं मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुपतेन देवेभ्यो वाचमुद्यातकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा शोभायै पितरोऽनुमदन्तु ॐ शान्तिः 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 शन्नो वातः पवतां मातरिश्वासन्नस्तपतु सूर्यः आशं भवन्तरश्वो रात्रिः प्रतिधीयतां शमुषाणो व्युच्छतु शमादित्य उदेतनः शिवानः चन्द्रमा भवसूर्यिका सरस्वती मातरेभ्यो वदन्तृषि इडायैवास्त्वशिवास्तु मत्वास्तुमन्तो भूयास्त्वमामास्तु श्रीस्मत्यवास्तु स भूयाद्यो स्वान्वेष्टिं च वयं विश्वः प्रतिष्ठावन्तो भूयास्त्वमा प्रतिष्ठाया आश्चित्स्मत्य प्रतिष्ठस्य भूयाद्यो स्वान्वेष्टिं च वयं विश्वः आवातवाहि भेषजं विवातवाहि यद्रवः स्वगुमभि विश्वभेषजो देवानां दूतईयसे वाल्मौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रवः प्रपद्ये स कृष्णाश्वः सहयं मे अस्ति तेन
भूः प्रपद्ये भुवः प्रपद्ये शुभः प्रपद्ये भूर्भुवः शुभः प्रपद्ये वायुं प्रपद्येन देवतां प्रपद्ये विमानमाकरं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्ये ॐ नमस्ते अन्तरिक्षं कुर्वन्तरं रहवत्रय सर्वदा त्रयधावातस्यास्पत्यमानतया स्वस्तिमानधारिणी प्राणापानो नित्योर्मापानं प्राणापानो मामादिष्टं मयि मेधां मयि त्वयां मयि यज्ञेनो ददातु मयि मेधां मयि त्वयां मयि विरजितेन ददातु मयि मेधां मयि प्रदां मयि सूर्यो राजो ददातु परिपातमस्मानरिष्टे विरक्तिनानोपदेभिः चन्द्रो रुद्रो वरुणो वामहन्तामदिसिन्धुः पृथिवी उदद्योः शयानश्चित्र आभुवधूति सदा पृथस्सखा कलयासतिष्ठया वृता हस्त्वा सत्यो मदानां वगुंहिष्ठो मत्सदन्धतः विभाजिदारिदेवसु अभीषणः सखीनामविराजरिगुणां शम्भवास्यूतिभिः अयस्सु पर्णावपदे दुरिन्दं प्रियमेधार्षयो नाथमानाः प्रबद्धान्तमूर्णिः पूर्तिचक्षुर्मुमुभ्यस्मान्निधयेव बद्धान् शन्नो देवीरभिष्टज आपो भवन्तु वीतये श्रेयोरभिष्टवन्तुनः ईशानावार्याणां श्रीयन्ति श्रीषणीनाम् आपो याचामि भेषजं सुमित्राण आपपोषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियं च भजन् विस्मः आपो हिष्ठामयो भुवस्तानपूर्ये दधातन मणिवर्णाय तिष्ठसे यो वश्रुतमोदस्य भार्येणः सुषमेमातः अस्मान् नमोऽयस्य चयाय जिन्वः आपो जयधातनः पृथिवी शान्ता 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 सामे शान्ता सुरभवेद अम्बरक्षतो शान्तन्तपायना शान्तं तन्मे शान्तकोशतकोशमयद यो शान्ता सावित्रेण शान्ता सामे शान्ता सुरभवेद पृथिवी शान्तिरन्तरिक्षतो शान्तिर्द्यौ शान्तिरतिः शान्तिरवान्तरधिया शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिः चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिर्जा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिः ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहं शान्त्या सर्वशान्त्या मह्यं विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एह श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्त मनोत्तिष्ठन्तु मामाश्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाविदुः उदायुषा स्वायुषो दोषधीना घोरसेनोत्पर्जन्यस्युष्मेनोदस्थाममुदाकुम्भनो तच्चक्षते महितं पुरस्ताच्छुत्वमुच्चरत् पश्येम शरदश्शतं जीवेम शरदश्शतं नन्दाम शरदश्शतं मोदाम शरदश्शतं भवाम शरदश्शतकं शृणवाम शरदश्शतं प्रब्रवाम शरदश्शतमजीरास्याम शरदश्शतं जोक्षसूर्यं दृशे योदरामपूर्णवाद्विभ्राजमानः मध्यात्सवा वृषभो मोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणस्योतन्यं ब्रह्मण आमेष्ठो ब्रह्मण आमपनमसिहादेयं पृथिवी ब्रह्मणा महीता प्रेमेण महरन्तरिक्षं निबन्धाधार पृथिवीं सदेवाङ्गिरां वेदभारया विमामद्वेदो विविश्रसतु मेधामनीषे माविशताकं समीते भोगस्य भव्यस्यावध्ये सर्वभाजनजानि सर्वभाजनजानि आभिर्भीर्भुर्यतो न पूर्णभाव्यानि भोगद्धमानः शन्नो अस्तु द्विपदे चतुष्पदे ओम शांति शांति शांतिः शन्नो मित्रश्चं वरुणः शन्नो भवत्परिषमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि कथं वदिष्यामि वदिष्यामि ब्रह्मावतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्
शान्तिः सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै ॐ शान्तिः सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै ओम शान्तिः ओम मित्रोऽसि वरुणोऽसि समहं विश्वैर्देवैः क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि स्योनामासीद शुषधामासीद मात्वाहि पुंसीत् मामाहि पुंसीत् विषधादधृतव्रतो वरुणः तस्यास्त्वा साम्राज्याय सुक्रतुः देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् अश्विनोर्भैषज्येन तेजसे ब्रह्मवर्चसा याभिषिञ्जामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् सरस्वती भैषज्येन वीर्यायान्नाद्यायाभिषिञ्जामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् इन्द्रसे तुल्येन श्रियैषसे बलायाभिषिञ्जामि अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुं सरस्वतीं सवितारं च भागिनं सोमं राजानं वरुणमग्निमन्वारभामहे आदित्यान् विष्णुं सूर्यं ब्रह्माणं च बृहस्पतिं देवस्य त्वा सवितुः प्रसवे विष्णोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् सरस्वत्यै वाचो यन्त्रेणार्थे स्वा साम्राज्येनाभिषिञ्जामि इन्द्रस्य बृहस्पते त्वा साम्राज्येनाभिषिञ्जामि वसवस्त्वा पुरस्तादभिषिञ्जन्तु गायत्रेण छन्दसा पुरुषास्त्वा दक्षिणतोऽभिषिञ्जन्तु त्रैष्टुभेन छन्दसा आदित्यास्त्वा पश्चादभिषिञ्चन्तु जागतेन छन्दसा विश्वे त्वा देवा उत्तरतोऽभिषिञ्चन्त्वानुष्टुभेन छन्दसा बृहस्पतिस्त्वपरिष्टादभिषिञ्चतु पान्तेन छन्दसा इमारुद्रायस्तरधन्मने गिरः क्षिप्रेषवे देवाय स्पधाम्ने अषाढाय सहमानाय मीषुषे सिग्मायुधाय भरता शृणोतनः द्वारन्तेभिरुद्रशन्तमेभिः शतगुहिमा अशीयभेषजेभिः यस्वद्वेषोऽपि धनन्यगुहः गमीवागुश्चादयस्वाभिषूचीः अर्हन्विभर्षिमानस्तोके आते पितर्मरुतागुं सुम्नमेतु मानः सूर्यस्य सन्दृशो योधाः अभ्यो वीरो अर्वरिक्षमेत देवामभ्यो गर्भजयानः यथा देवनहृणीशेन हगुंसि आवरश्रूर्णो रुद्रेह बोधि बृहत्पदेव विदधे सुवीराः परिणो रुद्रस्य हेतिस्तु हि श्रुतम् मेढष्टमारहं विभर्षि सुमग्ने रुद्र आवो राजानं नमुष्टु हि अस्तिरुष्ट सुषन्वायो विश्वस्य क्षैर्यभेषस्य यक्ष्वामहेशो मनसाय रुद्रन्नमो अभिर्देववसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिवर्षणः एते सहस्रमयुतं पाशामृत्योमर्त्याय हन्तवे तानि यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां गन्धिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो वाराह्यम्बायै नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आत्मनीयं समर्पयामि ॐ उपैतुमान् देवदखः कीर्तिश्च मणिनाथः प्रादुर्भूतोऽस्मिराष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुद्धोदकस्नानं समर्पयामि क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाण्यर्नोद मे गृहात् वस्त्रं समर्पयामि ॐ गन्धद्वारां दुरादर्शान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीकुं सर्वभूतानां ताभ्योपक्वये श्रियम् उपवीतं समर्पयामि वस्त्र उपवीतधारणानन्तरं शुद्ध आत्मनीयं समर्पयामि श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु वाराह्यम्बायै नमः आभरणानि समर्पयामि ॐ मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनागं रूपमन्नस्य वयि श्रीश्रयदायतः वाराह्यम्बायै नमः दिव्यश्रीचन्दनं समर्पयामि ॐ
ओम कर्दमेन प्रजा भूतामयि संभव कर्दम श्रियं वा श्रियमे कुले मातरं पद्ममालिनीं पाराख्यम्बायै नमः पुष्पाणि समर्पयामि गौर्यै नमः पद्मायै नमः शुच्यै नमः मेधायै नमः देवसेनायै नमः स्वधायै नमः स्वाहायै नमः मातृभ्यो नमः लोकमातृभ्यो नमः धृत्यै नमः पुष्ट्यै नमः तुष्ट्यै नमः आत्मनः कुलदेवतायै नमः ब्राह्म्यै नमः माहेश्वर्यै नमः ओमार्यै नमः वैष्णव्यै नमः वाराह्यै नमः इन्द्राण्यै नमः चामुण्डायै नमः वाराह्यम्बायै नमः नानाविधपरिमलपत्रपुष्पाक्षतान् समर्पयामि धूपम् ओम आवसृजन्तवृद्धानि विश्वेतपसमे गृहे देवीं मातरं प्रियं वासयमे कुले वाराह्यम्बायै नमः धूपमाघ्रापयामि वाराह्यम्बायै नमः धूपमाघ्रापयामि ओम आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदं ममावः वाराह्यम्बायै नमः साक्षात् दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नीराजनं दर्शयेत् ओम लेच निलबडन अंदर కూడా ओम कन्याहि कमनीयतां देवं भक्तिविराजितं आत्रेमो शिवविक्रमं देवसत्पूर्णदीपाभिः तत्तत्तामृदङ्गवेदभिः सत्यपरां भोरवं मन्त्राराधनपूर्वकं वाराह्यम्बायै नमः साक्षात् कर्पूर आनन्दमङ्गलदिव्यनीराजनं दर्शयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि नमस्करोमि वराही माता की जय ओम वराह ओम जातवेदसे सुरवाम सोमवराते यतो निजः दिवेदः सनः परुषदति दुर्गाण विश्वानावेव सन्धन्तरितात्यग्निः वराह मुखे विद्महे दण्डनाथाय धीमहि तन्नो हरिः प्रचोदयात् वाराह्यम्बायै नमः तव पादारविन्दयोः वेदोक्तदिव्य सुवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिणनमस्कारान् समर्पयामि यस्याः स्मृत्यादनामोक्त्या नमः पूजाक्रियादिषु न्यूनं सम्पूर्णदायानि सद्यो वन्दे नमच्छिदं मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तुते अनया ध्यानावाहनादि श्रीसूक्त पूजा विधानेन प्रातःकालार्चनेन भगवती सर्वात्मिका वाराही देवता सुप्रीता सुप्रसन्ना वरदा भवतु यत्फलं श्रीपरमेश्वरार्पणमस्तु ओम आभिर्गेर्भिर्यातोन पूर्णमाप्याय हरिवो वर्धमानः यदा स्तोत्रभ्यो महि गोत्रार्गादु भूरिष्ठमागमनेष्यामः परं भद्रावारिष्ठमाः ओम शान्ति शान्ति शान्तिः जय वराही माता की जय।